वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः, हैदराबाद नगरवासी, हैदराबाद नगरस्थ पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अस्मि। अद्य आद्यन्तवदेकस्मिन् इति सूत्रस्य प्रथमः पाठ्यांशः मया अध्याप्यते। अस्मिन् पाठ्यांशे एते मुख्याः अंशाः वर्तन्ते, ते मया इदानीं प्रोच्यन्ते। सिद्धान्तकौमुदीरीत्या आद्यन्तवदेकस्मिन् इति सूत्रार्थः मया विव्रियते। अवतारिका ग्रन्थः उच्यते, सूत्रस्यास्य प्रयोजनञ्च विव्रियते। सत्यन्यस्मिन् आद्यन्तवद्भावात् एकस्मिन् आद्यन्तवद्वचनम् इति वार्तिकम्। तत्र व्यपदेशिवद्वचनम् इति वार्तिकान्तरम्। सर्वकार्यसिद्ध्यर्थम् इदं वार्तिकं वक्तव्यं, नाम व्यपदेशिवद्भावः वक्तव्यः इति। प्रयोजनम् एकाजो द्वे प्रथमार्धं षत्वे चादेशसम्प्रत्ययार्धम् इति प्रयोजनरूपेण वार्तिकद्वयं प्रोक्तम् अत्र। अनन्तरं व्यपदेशिवद्भावो नैव वक्तव्यः, अवचनात् लोकविज्ञानात् सिद्धम् इति वार्तिकमुक्तम्। एवम् आद्यन्तवद्भावश्च शक्यः अवक्तुम् इति सूत्रमपि प्रत्याख्यातुं शक्यते इति भाष्ये प्रतिपादितं वर्तते। अत्र वार्तिकम् इदमस्ति, अपूर्वानुत्तरलक्षणत्वात् आद्यन्तयोः सिद्धमेकस्मिन् इति वार्तिकम्। वस्तुतः सूत्रमिदम् आवश्यकमिति अत्र भाष्यपङ्क्तिः एवं वर्तते, गोनर्दीयस्त्वाहा सत्यमेतत् सतित्वन्यस्मिन् इति। एवञ्च सूत्रम् आवश्यकमिति लब्धम्। एते अस्य पाठस्य मुख्याः अंशाः वर्तन्ते। इदानीम् अस्य पाठस्य उपोद्घातः भवतां सौकर्याय संक्षेपेण मया विव्रियते। सिद्धान्तकौमुद्यां हलन्तपुंलिङ्गप्रकरणे इदं सूत्रं पठितम् आद्यन्तवदेकस्मिन् इति। अस्य अवतारिकाग्रन्थः एवं वर्तते, इदं शब्दात् तृतीयाद्विवचने भ्यां प्रत्यये इदं भ्याम् इति स्थिते त्यदादीनामः इति सूत्रेण मकारस्य अकारे पररूपे यदा भ्याम् इति स्थिते हलिलोपः इति सूत्रेण यदः लोपे आभ्याम् इति जाते। इदानीं सुपिचा इति सूत्रेण दीर्घेण भाव्यम्, आभ्याम् इति रूपं भवति, परन्तु सुपिचा इति दीर्घस्य कः अर्थः? अदन्तस्य अङ्गस्य दीर्घः स्यात् ययादौ सुपिपरे इति। अत्र अकार एव अङ्गम्, अदन्तत्वम् अङ्गस्य कथं भवति, कथं दीर्घः सिद्ध्यति इत्यतः इदं सूत्रम् आरब्धम्। एकस्मिन् असहाये आदाविव अन्त इव च स्यात् इति उक्तत्वात् अत्र अन्तवद्भावेन अङ्गस्य अकारान्तत्वं सम्भवति, एकस्मिन् अकारे अकारान्तत्वं सम्भवति इति कृत्वा अत्र दीर्घः भवति, आभ्याम् इति रूपं सिद्ध्यति इत्युक्तम्। एवं प्रयोजनमपि प्रतिपादितं वर्तते। तत्र आद्युदात्तश्च इति सूत्रेण प्रत्ययस्य आदिः उदात्तः भवति इत्युक्तम्। उपगोरपत्यम् औपगवः इत्यत्र अण् प्रत्ययः वर्तते, सः केवलम् अकारः। प्रत्ययस्य आदिः कथं भवति इत्युक्तौ अनेन सूत्रेण आदिवद्भावेन प्रत्ययादित्वात् तस्यैव अकारस्य उदात्तस्वरः भवति इति तत्र उक्तं वर्तते। एवं सत्यन्यस्मिन् आद्यन्तवद्भावात् एकस्मिन् आद्यन्तवद्वचनम् इति वार्तिकं पठितम्।
अन्यस्मिन् सति यस्मात् पूर्वं नास्ति सः आदिः, अन्यस्मिन् सति यस्मात् परं नास्ति सः अन्तः। तत्र व्यपदेशिवद्वचनम् आद्यन्तवदेकस्मिन् इति सूत्रस्थाने व्यपदेशिवदेकस्मिन् इति पठितव्यम् इति वार्तिककारैः उक्तम्। अस्य अयम् अभिप्रायः आद्यन्तवदेकस्मिन् इति सूत्रेण केवलम् आद्यन्तापदिष्टानि कार्याण्येव सिद्ध्यन्ति, परन्तु व्यपदेशिवद्भावेन आद्यन्तापदिष्टानि कार्याणि सिद्ध्यन्ति, आद्यन्ता अनपदिष्टान्यपि कार्याणि सिद्ध्यन्ति इति व्यापक कार्यसिद्ध्यर्थम् इदं वार्तिकं व्यपदेशिवद्वचनम् इति वक्तव्यम् इति वार्तिककाराणाम् अभिप्रायः। तदेव उक्तं सर्वकार्यसिद्ध्यर्थं वार्तिकम् इति। किं प्रयोजनम् अस्य व्यपदेशिवद्वचनस्य इत्युक्तौ एकाचो द्वे प्रथमार्धम् इत्युक्तम्। तत्र लिटिधातोरनभ्यासस्य इत्यादि सूत्रेण तत्र धातोः एकाचः प्रथमस्य एकाचः द्वित्वं भवति, अजादेः धातोस्तु द्वितीयस्य एकाचः द्वित्वं भवति इत्युक्तम्। एकाचः इत्यस्य बहुव्रीहिसमासः एकः अच् यस्य सः एकाच् तस्य एकाचः इति। तत्र पचधातोः पठधातोः एकाच्त्वात् अर्थात् एकाच् विशिष्टत्वात् तत्र द्वित्वं भवेत्, परन्तु ईयाय आरा इत्यादौ इणुधातोः रुधातोश्च एकाच् रूपत्वात् एकाच् विशिष्टत्वाभावात् द्वित्वं न स्यात्, परन्तु व्यपदेशिवद्भावेन इदं सिद्ध्यति इति तत्र उक्तम्। एवं षत्वे चादेशसम्प्रत्ययार्थम् इति अनन्तरम् अन्यत् प्रयोजनवार्तिकं प्रोक्तम्। आदेशप्रत्ययो इति सूत्रेण तत्र आदेशः यः प्रत्ययावयवः सकारः तस्य षत्वं विहितम्। तत्र करिष्यति हरिष्यति इत्यादौ स्यप्रत्ययः तस्य स च अनेकाल् भवति, तस्य आदिः वर्णः सकारः तस्य षत्वं भवति, परन्तु यक्षत् वक्षत् इत्यादौ सिप् प्रत्ययः लेट् लकारे कृतः, सः केवलम् एकः सकारः एकाल् रूपः। प्रत्ययादित्वं कथं भवति सकारस्य? अतः व्यपदेशिवद्वचनेन तत्सिद्ध्यति इति तदपि उपपादितं। विवरणं तस्य अंशस्य कथनसमये मया दीयते। अनन्तरं व्यपदेशिवद्भावो नैव वक्तव्यः अवचनाल्लोकविज्ञानात् सिद्धम् इत्युक्तम्। वस्तुतः व्यपदेशिवद्भावः अत्र नैव वक्तव्यः, आवश्यकता नास्ति। अवचनात् लोकविज्ञानात् अर्थात् लोकव्यवहारात् इदं सिद्धम् इत्युक्तम्। तत्र व्यपदेशिवद्भावः लोके दृश्यते। तत्र बहुपुत्रसत्त्वे अयं मे ज्येष्ठः अयं मे मध्यमः अयं मे कनिष्ठः इति वक्तुं शक्यते। यदि एकपुत्रसत्त्वे अयं मे ज्येष्ठः अयं मे मध्यमः अयं मे कनिष्ठः इति व्यवहारः केवलं व्यपदेशिवद्भावेनैव वक्तव्यः। अतः लोकव्यवहारात् सिद्धमिति कृत्वा व्यपदेशिवद्भावः नैव वक्तव्यः इत्युक्तम्। एवं रीत्या आद्यन्तवद्भावोऽपि शक्यः अवक्तुम् इति इदं सूत्रं प्रत्याख्यातुं शक्यते इत्यपि तत्र प्रतिपादितं वर्तते। अत्र उपपादकम् इदं वार्तिकं नाम प्रत्याख्याने उपपादकम् इदं वार्तिकम् अस्ति अपूर्वानुत्तरलक्षणत्वात् आद्यन्तयोः सिद्धमेकस्मिन् इति। तत्र इतः प्राक् किमुक्तं? सत्यन्यस्मिन् यस्मात् पूर्वं नास्ति सः आदिः इत्युक्तं, परन्तु सत्यन्यस्मिन् इति त्यज्यते। यस्मात् पूर्वं नास्ति सः आदिः, यस्मात् परं नास्ति सः अन्तः इत्येव उच्यते। एवञ्च एतादृशरीत्या आदिवर्णत्वम् अन्तवर्णत्वं च तत्तस्थलेषु सिद्धं भवति इति कृत्वा इदं सूत्रमपि त्यक्तुं शक्यम् इति उक्त्वा अन्ततः एवं भाष्ये वर्तते गोनर्दीयस्त्वाहा सत्यमेतत् सतित्वन्यस्मिन् इति। अन्यस्मिन् सति इति अवश्यं वक्तव्यं। केवलं यस्मात् पूर्वं नास्ति सः
आदिः यस्मात् परं नास्ति सः अन्तः इति नैव वक्तव्यं सतित्वन्यस्मिन् इति अवश्यं वक्तव्यम् इति गोनर्दीयस्त्वाः अर्थात् भाष्यकारस्त्वाः इति अत्र प्रतिपादितं वर्तते। एते विषयाः अस्मिन् पाठ्यांशे तत्तत् अंशनिरूपणसन्दर्भे विवरणरूपेण मया उच्यन्ते। इदानीम् आद्यन्तवदेकस्मिन् इति सूत्रस्य सिद्धान्तकौमुदीरीत्या अर्थः मया प्रतिपाद्यते। आद्यन्तवत् एकस्मिन् इति पदच्छेदः। आदिश्च अन्तश्च आद्यन्तौ आद्यन्तयोः इव आद्यन्तवत्। आद्यन्तयोः इति सप्तम्यन्तपदं, तत्र तस्यैव इति सप्तम्यन्ताद्वति प्रत्ययः आद्यन्तवत् इति रूपं भवति। एकस्मिन् क्रियमाणं कार्यम् आदाविव अन्त इव च स्यात् इति सूत्रस्य अर्थः। सिद्धान्तकौमुद्यां हलन्तपुंलिङ्गप्रकरणे आभ्यामित्यत्र सुपिचेति दीर्घः न प्राप्नोति इत्याशङ्क्य इदं सूत्रम् आरब्धम्। उपोद्घाते मया उक्तं, पुनरेकवारं मया स्मार्यते। इदं शब्दात् भ्यां प्रत्यये त्यदाद्यत्वे पररूपे हलिलोपः इति यदः लोपे आभ्यामिति स्थिते सुपिचा इति दीर्घः कथं भविष्यति? यतः अदन्तस्य अङ्गस्य दीर्घः स्यात् इति सुपिचा इति सूत्रस्य अर्थः। अत्र आभ्याम् इत्यवस्थायाम् अकार एव अङ्गम्। अकारान्तत्वं ह्रस्वाकारान्तत्वम् अङ्गस्य कथं वा सिद्ध्यति इति दीर्घस्य अप्राप्तिमाशङ्क्य इदं सूत्रम् आरब्धम्। एवञ्च किं भवति? एकस्मिन् असहाये आदाविव अन्त इव च स्यात् इत्युक्तत्वात् अत्र असहायः अयम् अकारः इति कृत्वा तस्मिन् अन्त इव नाम अन्तवद्भावस्य उक्तत्वात् अन्तवत्वं वर्तते, अकारान्तत्वं वर्तते, अदन्ताङ्गत्वं वर्तते इति कृत्वा आभ्याम् इत्यवस्थायां सुपिचा इति दीर्घः सिद्धो भवति। अस्मिन् सूत्रे एकस्मिन् इत्यस्य किं प्रयोजनमित्यपि चिन्त्यते। यदि असहाये यदि नोच्यते तर्हि दरिद्राधातोः इकारान्तत्वं स्यात्। वस्तुतः दरिद्राधातुः आकारान्तः, परन्तु मध्ये इकारः अस्ति किल। यदि एकस्मिन् इति नास्ति चेत् तर्हि असहाये इति नास्ति चेत् ससहायेपि आद्यन्तवद्भावौ स्याताम्। अतः अत्र अन्तवद्भावेन दरिद्राधातौ इकारान्तत्वे एरच् सूत्रेण अच् प्रत्ययः स्यात्। अतः एकस्मिन् इत्युक्तम् असहाये इत्यर्थः। एवं संक्षेपेण अत्रैव मया भवतां सौकर्याय आदिवद्भावस्य किं प्रयोजनम्, अन्तवद्भावस्य किं प्रयोजनम् इत्यपि वर्ण्यते। आदिवद्भावस्य इदं प्रयोजनम् औपगवः इत्यत्र आद्युदातश्च इति सूत्रेण प्रत्ययस्य आदिः उदात्तः भवति इति स्वरप्राप्तिः प्रयोजनम्। उपगोः अपत्यं पुमान् इत्यर्थे तस्यापत्यम् इति सूत्रेण अण् प्रत्यये उपगु आ इति स्थिते तद्धितेष्वचामादेः इति सूत्रेण आदिवृद्धौ औपगु आ इति जाते वोर्गुणः इति सूत्रेण गुणे एचोयवायावः इति सूत्रेण अवादेशे औपगवः इति रूपं भवति। आद्युदात्तश्च इति सूत्रेण प्रत्ययस्य आदिः उदात्तः भवति इत्युक्तम्। अत्र स्वरस्य प्राप्तियोग्यः वर्णः अच्। अण् प्रत्यये एक एव अच् वर्तते, तस्य आदित्वं कथं भवति? आदित्वाभावे आद्युदात्तश्च इति उदात्तस्वरः कथं भवति इत्युक्तौ अनेन सूत्रेण आदिवद्भावस्य उक्तत्वात् तस्मिन्नेव एकस्मिन् असहाये अकारे आदिवत्वस्य सिद्धत्वात् प्रत्ययादित्वस्य सिद्धत्वात् तस्य उदात्तस्वरः सिद्धो भवति। एवम् अन्तवद्भावस्य इदं प्रयोजनम् आभ्यामित्यत्र सुपिचेति दीर्घः। इतः प्राक् मया उपपादितम् आभ्यामिति स्थिते अन्तवद्भावेन अकारान्ताङ्गत्वं स्वीकृत्य सुपिच इति सूत्रेण दीर्घः सिद्धो भवति, आभ्यामिति रूपं भवति। एवं रीत्या संक्षेपेण आद्यन्तवदेकस्मिन् सूत्रस्य अर्थः मया वर्णितः। महाभाष्ये अस्य सूत्रस्य
प्रयोजनवार्तिकम् एवम् उक्तम्। सत्यन्यस्मिन् आद्यन्तवद्भावात् एकस्मिन् आद्यन्तवद्वचनम् इति। आदिर्नाम कः अन्तो नाम कः इत्युक्तौ एवं वक्तव्यं। सत्यन्यस्मिन् नाम अन्यस्मिन् सति यस्मात् पूर्वं नास्ति सः आदिः, अन्यस्मिन् सति यस्मात् परः नास्ति सः अन्तः इति। एवञ्च यदा सत्यन्यस्मिन् इति दलं दत्तं तदा एकस्मिन् असहाये वर्णे आद्यन्तवद्वचनम् अवश्यं वक्तव्यम् इति सूत्रप्रयोजनवार्तिकम् अत्र प्रथमतः भाष्यकारैः उक्तम्। अनन्तरं किमुक्तं तत्र व्यपदेशिवद्वचनम्। आद्यन्तवदेकस्मिन् इति सूत्रे आद्यन्तवत् इति पदस्थाने व्यपदेशिवत् इति पदं योजनीयम्। नाम इदं सूत्रं भवति व्यपदेशिवद्वचनम् इति। इदानीम् आद्यन्तवद् एकस्मिन् इति न भवति, किन्तु व्यपदेशिवद् एकस्मिन् इति सूत्रं भवति। व्यपदेशिवद् एकस्मिन् इति परिभाषारूपेणापि शास्त्रे प्रसिद्धा वर्तते। इदानीं सूत्रमिति भवद्भिः मन्तव्यम्। विशिष्टः अपदेशः व्यपदेशः, व्यपदेशः अस्यास्तीति व्यपदेशी, व्यपदेशिनि इव व्यपदेशिवतु तत्र तस्यैव इति सप्तम्यन्ताद्वतिः वक्तव्यः। यत्र व्यपदेशहेत्वभावात् अविद्यमानव्यपदेशः वर्तते तत्र व्यपदेशिवद्वचनम् इति इदानीम् अर्थः फलितः। कुतः आद्यन्तवदेकस्मिन् इति सूत्रस्थाने व्यपदेशिवदेकस्मिन् इति कुतः वक्तव्यम् इत्युक्तौ सर्वकार्यसिद्ध्यर्थम् इदं वार्तिकं कर्तव्यम् इति भाष्ये उक्तम्। व्यापककार्यसिद्ध्यर्थम् इदं वार्तिकं वक्तव्यम् इति। तत्र आद्यन्तवदेकस्मिन् इति सूत्रेण यानि कार्याणि आद्यन्तापदिष्टानि भवन्ति तानि कार्याण्येव सिद्ध्यन्ति अनेन सूत्रेण आद्यन्तवदेकस्मिन् इति सूत्रेण। परन्तु यानि कार्याणि आद्यन्ता अनपदिष्टानि कार्याणि भवन्ति, उदाहरणार्थम् एकाचो द्वे प्रथमस्य, आदेशप्रत्ययोः इत्यादि सूत्राणि तत्र आद्यन्ता अनपदिष्टानि कार्याणि यानि भवन्ति तत्रापि व्यपदेशिवद्भावसिद्ध्यर्थम् इदं वार्तिकं वक्तव्यम् इति तत्र भाष्ये उक्तम्। उदाहरणं मया एकं दीयते, अस्यापत्यम् इहि इति। तत्र अस्य अपत्यम् इत्यर्थे अत इ इति सूत्रेण अदन्तात् प्रातिपदिकात् इ प्रत्ययः विहितः। अत्र अकार एव प्रातिपदिकम्, अकारान्तं प्रातिपदिकं नास्ति। तर्हि अत इ सूत्रेण इ प्रत्ययाभावे इहि इति रूपं न भवति। पश्यन्तु, दाशरथिः इति रूपं वर्तते। दशरथस्य अपत्यं पुमान् इत्यर्थे अत इ इति सूत्रेण दशरथशब्दस्य अनेकाच्त्वात् ह्रस्वाकारान्तत्वात् इ प्रत्यये दाशरथिः इति रूपं भवति। परन्तु अत्र अ इति शब्दः केवल अकाररूपः, अकारान्तः न भवति इति कृत्वा इ प्रत्ययः न स्यात्। तत्र व्यपदेशिवद्भावेन एकस्मिन् अकारे अकारान्तत्वम् आगतमिति कृत्वा अत इ सूत्रेण इ प्रत्ययः सिद्धो भवति।
एवं व्यपदेशिवदेकस्मिन् इति न्यासे एकस्मिन् इति पदं किमर्थं दत्तमित्यपि मया वर्ण्यते। एकस्मिन् इत्युक्तौ असहाये इत्यर्थः। तत्र दरिद्राधातोः इकारान्तत्वं वार्यते अनेन विशेषणेन। यदि एकस्मिन् इति पदं नास्ति चेत् तस्मिन् सूत्रे अत्रापि व्यपदेशवद्भावः प्रवर्तेत। व्यपदेशवद्भावे दरिद्राधातुः इकारान्तोऽपि भवति इति कृत्वा एरच् इति सूत्रेण अच् प्रत्ययापत्तिः दोषः। एकस्मिन् इत्युक्तौ तु अत्र इकारः ससहायः, यतः अन्यौ द्वौ अचौ वर्तेते, अतः असहायः न भवति इति कृत्वा अत्र व्यपदेशवद्भावः न प्रवर्तते। एवम् अन्यदुदाहरणं सभासन्नयने भवः इत्यर्थे सभासन्नयन शब्दोऽपि यदि आकारादिः स्यात्, सभा इत्यत्र भकारोत्तरवर्ती आकारः वर्तते, एवञ्च यदि अयं शब्दः सभाशब्दः अथवा सभासन्नयनशब्दः आकारादिः स्यात् तर्हि किं भवति? इदं वृद्धप्रातिपदिकं भवति। वृद्धिर्यस्य चामादिस्तद्वृद्धम् इति सूत्रम्। यदि आदिवर्णः आद्यच् वृद्धिसंज्ञकः भवति चेत् तस्य प्रातिपदिकस्य वृद्धमिति संज्ञा। एवञ्च यदि सभासन्नयनशब्दः वृद्धप्रातिपदिकं स्यात् तर्हि वृद्धाच्छः इति सूत्रेण छप्रत्ययापत्तिः दोषः। एकस्मिन् इत्युक्तौ अयं दोषः नास्ति, यतः अयम् आकारः ससहायः, यतः बहवः अन्ये अचः वर्तन्ते, अतः ससहायः इति कृत्वा असहायः न भवति इति कृत्वा अत्र व्यपदेशवद्भावः न प्रवर्तते। आकारादित्वं नास्ति, वृद्धप्रातिपदिकत्वं नास्ति, अतः वृद्धाच्छः इति सूत्रेण छप्रत्ययस्य आपत्तिरपि नास्ति इति अस्य वार्तिकस्य अयमर्थः। वार्तिकमित्युक्तौ सत्यन्यस्मिन् आद्यन्तवद्भावात् एकस्मिन् आद्यन्तवद्वचनमिति वार्तिकस्य अयमर्थः। आद्यन्तवदेकस्मिन् इति सूत्रस्थाने व्यपदेशिवदेकस्मिन् इति न्यासे प्रयोजनप्रदर्शनपरं भाष्यवार्तिकम् एवं वर्तते। एकाचो द्वे प्रथमार्धम् इति। तत्र एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य इति अधिकारसूत्रद्वयं वर्तते। लिटिधातोरणभ्यासस्य इत्यादौ अनुवर्तते। एकं सूत्रं स्वीकुर्मः लिटिधातोरणभ्यासस्य इति। लिटिपरे धात्ववयवस्य एकाचः प्रथमस्य द्वे स्तः अजादेस्तु द्वितीयस्य एकाचः द्वे स्तः इति। एकाचः इत्यस्य एकः अच् यशसः एकाच् तस्य इति बहुव्रीहिसमासः। इदं द्वित्वं पपाच पपाठ इत्यादावेव स्यात् यदि व्यपदेशिवद्भावः नाङ्गीक्रियते। कथमित्युक्तौ पच धातुः अनेकाल् भवति, अतः अयं धातुः एकाच् धातुः भवति, अथवा पच धातोः आद्यवयवः इत्युक्तौ स एव पच्चिति, सः एकाच्चिति, तस्य द्वित्वं भवति पच् पच् आ। अनन्तरम् अभ्यासकार्यादिषु कृतेषु पपच् आ अत उपधायाः इति उपधावृद्धौ पपाच, एवं पठधातोः पपाठ। अत्र पच् इत्यस्य एकाच्त्वात् तस्य द्वित्वं भवति, परन्तु ईयाया आरा इत्यादौ व्यपदेशिवद्भावः यदि न स्वीक्रियते तर्हि अत्र द्वित्वं न स्यात्। इदं पुनः मया उच्यते।
व्यपदेशिवद्भावस्य पपाच पपाठ इत्यत्र नावश्यकता। इयाया आरा इत्यादौ तु व्यपदेशिवद्भावे स्वीकृते एव तत्र द्वित्वं भवति। कथम् इति वदामि। इण् धातोः लिटि प्रथमपुरुषे एकवचने तिप्रत्यये तस्य परस्मैपदानां नलतुसु स्थल थुसणल्वमाः इति सूत्रेण नलादेशे इ आ इति स्थिते इदानीं लिटि धातोरनभ्यासस्य इति सूत्रेण धातोः एकाचः द्वित्वं कर्तव्यम्। अत्र इ इति एकाच् इति कथं भवति? सः एकाज् रूपः, एकाज् विशिष्टः न भवति, द्वित्वं न स्यात्। एवम् आरा इत्यत्र ऋ धातोः लिटि तिपि णलि अत्रापि अरुवर्णस्य एकाज् रूपत्वात् एकाज् विशिष्टत्वाभावात् द्वित्वं न स्यात्, आरा इति रूपं न स्यात्। अतः व्यपदेशिवद्भावाश्रयणे एकस्यैव इकारस्य एकाज् विशिष्टत्वात् तस्यैव एकाचः द्वित्वं भवति, इयाया इति रूपं भवति। एवम् आरा इत्यत्रापि एकस्यैव अरुवर्णस्य एकाज् विशिष्टत्वं भवति, द्वित्वं भवति, आरा इति रूपं भवति। एवञ्च व्यपदेशिवद्भावाश्रयणस्य इदमेव प्रयोजनमिति अस्माभिः मन्तव्यम्। वस्तुतः अत्र आद्यन्तपदेकस्मिन्निति सूत्राश्रयणे तु अत्र द्वित्वं न भवति इति भवद्भिः आलोचनीयम्। यतः अत्र आद्यन्तवद्भावस्य प्रसक्तिः नास्ति, परन्तु व्यपदेशिवद्भावेन तु एकाज् विशिष्टत्वं वक्तुं शक्यते इति कृत्वा उभयत्र द्वित्वं वक्तुं शक्यते इति न्यासस्य इदं प्रथमं प्रयोजनम्। व्यपदेशिवदेकस्मिन् इति न्यासस्य अन्यत् प्रयोजनवार्तिकं वर्तते। षत्वे चादेशसम्प्रत्ययार्थम् इति। षत्वसिद्धिः प्रयोजनमिति सामान्यतः अर्थः। आदेशप्रत्ययोः इति सूत्रेण षत्वसिद्धिः इत्यर्थः। आदेशप्रत्ययोः इति सूत्रस्य अर्थः मया उच्यते। इदम् एकपदं सूत्रम्। अस्मिन् सूत्रे प्रत्ययपदं प्रत्ययावयवपरम्, अपदान्तस्य मूर्धन्यः इत्यधिक्रियते, इण्कोः इत्यधिक्रियते, सहे साडः सः इति सूत्रात् सः इत्यनुवर्तते। एवञ्च इण्कवर्गाभ्यां परस्य अपदान्तस्य आदेशः प्रत्ययावयवश्च यः सकारः तस्य मूर्धन्यादेशः भवति। मूर्धन्यादेशः इत्युक्तौ कः वर्णः इत्युक्तौ विवृताघोषस्य सस्य तादृश एव शः इत्युक्तम्। एवञ्च षकारः भवति इत्यागतम्। इदानीम् अत्र विशेषः अस्ति, प्रत्ययावयवश्च यः सकारः इत्युक्तं किल। इदानीम् इदं षत्वं करिष्यति हरिष्यति इत्यादावेव स्यात् इति। कृञि धातोः लृटि तिप्रत्यये स्यतासील् लुटोः इति सूत्रेण स्यप्रत्यये आर्धधातुकस्य ड्वलादेः इति सूत्रेण इडागमे सार्वधातुक आर्धधातुकयोः इति सूत्रेण गुणे कर् इ स्याति इत्यवस्थायां वस्तुतः अत्र इण्कवर्गाभ्यां परः यः प्रत्ययावयवः सकारः इत्युक्तौ स्य प्रत्ययगतः सकारः तस्य षत्वं भवति, करिष्यति इति रूपं भवति। एवं हरिष्यति इत्यत्रापि हृञि धातोः लृटि तिपि स्यप्रत्यये स्यप्रत्ययस्य अनन्तरम् इडागमे स्यप्रत्ययस्य अनेकाल्त्वात् प्रत्ययावयवः यः सकारः इत्युक्तौ सकारः वर्तते इति कृत्वा तत्र आदेशप्रत्ययोः सूत्रेण षत्वं भवति, हरिष्यति इति रूपं सिद्ध्यति। इदानीं व्यपदेशिवद्भावानाश्रयणे इदं षत्वम् इन्द्रो मा वक्षत् स देवान् यक्षत् इत्यादौ न स्यात्।
वह धातोः यज धातोश्च लेट् लकारे तिपि तिपः इकारस्य लोपे तिपः लेटोडाटौ इति अडागमे सिप् प्रत्यये सिपः सकारस्य इदानीम् आदेश प्रत्ययो इति सूत्रेण षत्वं कर्तव्यं, परन्तु सिपः सकारः एकाल् स एव प्रत्ययः। प्रत्ययस्य अवयवः कथं भवति? सकारः। अतः प्रत्ययावयवत्वाभावात् सिपः सकारस्य षत्वं न स्यात्। यदि व्यपदेशवद्भावः स्वीक्रियते चेत् एकस्मिन्नेव सकारे प्रत्यये प्रत्ययावयवत्वमपि व्यपदेशवद्भावेन स्वीक्रियते इति कृत्वा आदेशप्रत्ययो हि सूत्रेण षत्वं सिद्धं भवति। वक्षत् यक्षत् इत्यादि रूपाणि सिद्ध्यन्ति। इदं भवद्भिः आलोचनीयम्। आद्यन्तवदेकस्मिन्निति सूत्रसद्भावे तु इदं प्रयोजनं न सिद्ध्यति। इदं कार्यम् आद्यन्तापदिष्टं कार्यं नास्ति। व्यपदेशवद्भावाङ्गीकारे तु अत्र प्रयोजनं सिद्धं भवति इति न्यासस्य द्वितीयं प्रयोजनं मया उक्तम्। एतावत् पर्यन्तम् आद्यन्तवदेकस्मिन् इति सूत्रस्थाने व्यपदेशवदेकस्मिन् इति सूत्रं कार्यम् इति उक्तं किल। इदानीम् इदमुच्यते व्यपदेशवद्भावः नैव वक्तव्यः इति। अत्र इदं वार्तिकं वर्तते। अवचनाल् लोकविज्ञानात् सिद्धम् इति। न विद्यते वचनं यस्य तत् अवचनं। लोकस्य विज्ञानं लोकविज्ञानं तस्मात् लोकविज्ञानात् विज्ञानशब्दस्य व्यवहारः अर्थः। वचनरहितात् लोकव्यवहारात् इदं सिद्धमिति कृत्वा व्यपदेशवद्भावः नैव वक्तव्यः इति। कथं लोकव्यवहारः इत्युक्तौ तत्र प्रथमतः भाष्यकारैः एवम् उदाहरणं दत्तं। शालासमुदायः ग्रामः, एकस्यां शालायामपि ग्रामः इति व्यवहारः अस्ति, एकशालः ग्रामः इति। परन्तु इदम् उदाहरणं कथं भवितुमर्हति? तत्र शाला समुदायः ग्रामः इति भवद्भिः उच्यते किल, परन्तु तत्र बहुष्वर्थेषु ग्रामशब्दस्य प्रयोगः अस्ति। अतः तत्र कथञ्चित् अन्यादृशरीत्यापि समन्वयः कर्तुं शक्यते इति प्रतिपादितम्। अनन्तरम् अन्यदुदाहरणम् उक्तं। वर्णसमुदायः पदमिति। एकवर्णं पदं भवति इति प्रयोगः कथं भवितुमर्हति? यतः वर्णसमुदायः पदं भवति, एकवर्णं पदमिति कथं सङ्गच्छते इत्युक्तौ व्यपदेशवद्भावेन इति। अत्रापि अन्यादृशरीत्या वक्तुं शक्यते इति भाष्यकारैः प्रतिपादितम्। तत्र पदशब्दस्य अर्थः इति कृत्वा नास्ति दोषः इत्यपि। अन्ततः भाष्यकारैः लोकव्यवहारस्य त्रीणि उदाहरणानि दत्तानि। बहुषु पुत्रेषु इति प्रथमदृष्टान्तः। इतः प्रागपि मया उक्तं। बहुषु पुत्रेषु सत्सु अयं व्यवहारः घटते। अयं मे ज्येष्ठः, अयं मे मध्यमः, अयं मे कनिष्ठः इति। यदा एकस्मिन्नेव पुत्रे अयं मे मध्यम, अयं मे ज्येष्ठः, अयं मे मध्यमः, अयं मे कनिष्ठः इति व्यवहारः कथं सङ्गच्छते इत्युक्तौ व्यपदेशवद्भावेन एव इति अस्माभिः वक्तव्यम्। एवम् असूतायाम् अशोष्यमाणायाञ्च अयं व्यवहारः प्रथमगर्भेण हता इति। प्रथमत्वं गर्भे कथं वा घटते? यतः इयम् असूता
अशोष्यमाणा च इत्युक्तौ अत्र व्यपदेशवद्भावेनैव प्रथमत्वं वक्तव्यम्। एवम् अनेत्य अनाजिगमिषुः आह इदं मे प्रथममागमनम् इति। एतावत्पर्यन्तं नागतवान्, इतः परं नागच्छति, तदानीम् एकमेव आगमनम्, इदं मे प्रथमम् आगमनम् इति। आगमने प्रथमत्वव्यवहारः कथं घटते इत्युक्तौ व्यपदेशवद्भावेनैव वक्तव्यम्। एवं रीत्या लोकव्यवहारः वर्तते इति कृत्वा शास्त्रेपि अयं व्यपदेशवद्भावः आद्रियते इति कृत्वा न कोऽपि दोषः, व्यपदेशवद्भावः नैव वक्तव्यः इति भाष्यकारैः प्रतिपादितम्। अन्ततः आद्यन्तवद्भावश्च शक्यो वक्तुम् इति उक्तं भाष्ये। नाम सूत्रप्रत्याख्यानपरम् इदं भाष्यमिति अस्माभिः मन्तव्यम्। सूत्रमिदं प्रत्याख्यातुं शक्यते। तत्र अपूर्वानुत्तरलक्षणत्वात् आद्यन्तयोः सिद्धमेकस्मिन् इति वार्तिकम्। तत्र आद्यन्तयोः अपूर्वानुत्तरलक्षणत्वम् अर्थात् सत्यन्यस्मिन् यस्मात् पूर्वं नास्ति सः आदिः इति नोच्यते। केवलं यस्मात् पूर्वं नास्ति सः आदिः, यस्मात् परं नास्ति सः अन्तः इत्येव अस्माभिः उच्यते। एवञ्च एकस्मिन् असहाये इदम् आदिवत्वं वा अन्तवत्वं वा सिद्धमिति कृत्वा इदं सूत्रं नावश्यकम् इति। अन्ततः प्रत्याख्यानं नासम्भवी, इदं सूत्रम् आवश्यकमेव इति इयं भाष्यपङ्क्तिः वर्तते। गोनर्दीयस्त्वाः सत्यमेतत् सतित्वन्यस्मिन् इति। तत्र आदेः लक्षणम् अन्तस्य लक्षणं च सतित्वन्यस्मिन् इति विशेषण घटितमेव वक्तव्यम्। अन्यस्मिन् सति यस्मात् पूर्वं नास्ति सः आदिः, अन्यस्मिन् सति यस्मात् परं नास्ति सः अन्तः इत्येव वक्तव्यम्। तत्र इदं व्याख्यानम् अस्ति, न हि अनपेक्षितप्रतियोगिनोः आद्यन्तयोः प्रवृत्तिः इति। तस्मात् एकस्मिन् मुख्यः आद्यन्तव्यपदेशः नास्ति इति कृत्वा तत्र आद्यन्तव्यपदेशार्थम् इदम् आद्यन्तवदेकस्मिन् इति सूत्रम् आवश्यकम्।